श्री वासवी स्तोत्रम्। कैलासाचलसन्निभे गिरिपुरे सौवर्णशृङ्गे महास्तम्भोद्यन्मणिमण्टपे सुरुचिराप्रान्ते च सिंहासने आसीनं सकलामरार्चितपदां भक्तार्तिविध्वंसिनीं वन्दे वासवी कन्याकं स्मितमुखीं सर्वार्थदामम्बिकाम्। नमस्ते वासवी देवी, नमस्ते विश्वपावनी, नमस्ते व्रतसम्बद्धा कौमात्रे ते नमो नमः। नमस्ते भयसंहारी, नमस्ते भवनाशिनी, नमस्ते भाग्यदा देवी वासवी ते नमो नमः। नमस्ते अद्भुत सन्धाना, नमस्ते भद्ररूपिणी, नमस्ते पद्मपत्राक्षी सुन्दराङ्गी नमो नमः। नमस्ते विबुधानन्दा, नमस्ते भक्तरञ्जनी, नमस्ते योगसंयुक्ता वाणिक्यान्या नमो नमः। नमस्ते बुध संसेव्या, नमस्ते मङ्गलप्रदे, नमस्ते शीतलापाङ्गी शाङ्करी ते नमो नमः। नमस्ते जगन्माता, नमस्ते कामदायिनी, नमस्ते भक्तनिलया वरदे ते नमो नमः। नमस्ते सिद्धसंसेव्या, नमस्ते चारुहासिनी, नमस्ते अद्भुत कल्याणी शर्वाणी ते नमो नमः। नमस्ते भक्तसंरक्ष दीक्षा सम्बद्ध कङ्कणा, नमस्ते सर्वकाम्यार्थ वरदे ते नमो नमः। देवीं प्रणम्य सद्भक्त्या सर्वकाम्यार्थसम्पदान् लभते नात्र सन्देहो देहन्ते मुक्तिमान् भवेत्। इति श्रीमाता कन्यका परमेश्वरी देव्यै नमः।